अथैकादशः सर्गः। अग्रतः प्रययौ रामः सीता मध्ये सुशोभना, पृष्ठतस्तु धनुष्पाणिर्लक्ष्मणो नु जगामः। तौ पश्यमानौ विविधान् शैलप्रस्थान् वनानि च, नदीश्च विविधा रम्या जग्मतुः सह सीतया। सारसांश्चक्रवाकांश्च नदीपुलिनचारिणः, सरांसि च सपद्मानि युतानि जलजैः खगैः। यूथबद्धांश्च पृषतान् मदोन्मत्तान् मिषाणिनः, महिषांश्च वराहांश्च गजांश्च द्रुमवैरिणः। ते गत्वा दूरमध्वानम् लम्बमाने दिवाकरे, ददृशुः सहिता रम्यम् तटाकम् योजनायुतम्। पद्मपुष्करसम्बाधम् गजयूथैरलङ्कृतम्, सारसैर्हंसकादम्बैः सङ्कुलम् जलजातिभिः। प्रसन्नसलिले रम्ये तस्मिन् सरसि शुश्रुवे, गीतवादित्रनिर्घोषो न तु कश्चन दृश्यते। ततः कौतूहलाद्रामो लक्ष्मणश्च महारथः, मुनिम् धर्मभृतम् नाम प्रष्टुम् समुपचक्रमे। इदमत्यद्भुतम् श्रुत्वा सर्वेषाम् नो महामुने, कौतूहलम् महज्जातम् किमिदम् साधु कथ्यता। तेनैव मुक्तो धर्मात्मा राघवेण मुनिस्तदा, प्रभावम् सरसः क्षिप्रमाख्यातुमुपचक्रमे। इदम् पञ्चाप्सरो नाम तटाकम् सार्वकालिकम्, निर्मितम् तपसा राममुनिना माण्डकर्णिना। सहितेऽपेतपस्तीव्रम् माण्डकर्णिर्महामुनिः, 10 वर्षसहस्राणि वायुभक्षो जलाशये। ततः प्रव्यथिताः सर्वे देवाः साग्निपुरोगमाः, अब्रुवन्वचनम् सर्वे परस्परसमागताः। अस्माकम् कस्यचित् स्थानमेष प्रार्थयते मुनिः, इति संविघ्नमनसः सर्वे तत्र दिवौकसः। ततः कर्तुम् तपो विघ्नम् सर्वदेवैर्नियोजिताः, प्रधानाप्सरसः 5 विद्युच्चलितवर्चसः। अप्सरोभिस्ततस्ताभिर्मुनिर्दृष्टपरावरः, नीतो मदनवश्यत्वम् देवानाम् कार्यसिद्धये। ताश्चैवाप्सरसः 5 मुनेः पत्नीत्वमागताः, तटाके निर्मितम् तासाम् तस्मिन्नन्तर्हितम् गृहम्। तत्रैवाप्सरसः 5 निवसन्त्यो यथा सुखम्, रमयन्ति तपो योगान् मुनिम् यौवनमास्थितम्। तासाम् सङ्क्रीडमानानामेष वादित्रनिस्वनः, श्रूयते भूषणोन्मिश्रो गीतशब्दो मनोहरः। आश्चर्यमिति तस्यैतद्वचनम् भावितात्मनः, राघवः प्रतिजग्राह सह भ्रात्रा महायशाः। एवम् कथयमानः स ददर्शाश्रममण्डलम्, कुशचीरपरिक्षिप्तम् ब्राह्म्या लक्ष्म्या समावृतम्। प्रविश्य सह वैदेह्या लक्ष्मणेन च राघवः, तदा तस्मिन् स काकुत्स्थः श्रीमत्याश्रममण्डले। उषित्वा स सुखम् तत्र पूज्यमानो महर्षिभिः, जगाम चाश्रमांस्तेषाम् पर्यायेण तपस्विना। येषामुषितवान् पूर्वम् सकाशे स महास्त्रवित्, क्वचित् परिदशान्मासानेकसंवत्सरम् क्वचित्, क्वचिच्च 4 मासान् 5 6 च परान् क्वचित्, अपरत्राधिकान्मासानध्यर्थमधिकम् क्वचित्, 3 मासानष्टमासांश्च राघवोऽन्यवसत्सुखम्। तत्र संवसतस्तस्य मुनीनामाश्रमेषु वै, रमतश्चानुकूल्येन ययुः संवत्सरा 10। परिसृत्य च धर्मज्ञो राघवः सह सीतया, सुतीक्ष्णस्याश्रमपदम् पुनरेवाजगामः। सतमाश्रममागम्य मुनिभिः परिपूजितः, तत्रापिन्यवसद्रामः किञ्चित्कालमरिन्दमः। अथाश्रमस्थो विनयात् कदाचित्तम् महामुनिम्, उपासीनः स काकुत्स्थः सुतीक्ष्णमिदमब्रवीत्। अस्मिन्नरण्ये भगवन्नगस्त्यो मुनिसत्तमः,
वसतीति मया नित्यम् कथाः कथयताम् श्रुतम् न तु जानामि तम् देशम् वनस्यास्य महत्तया कुत्राश्रमपदम् रम्यम् महर्षेस्तस्य धीमतः प्रसादार्थम् भगवतः सानुजः सह सीतया अगस्त्यमधिगच्छेयमभिवादयितुम् मुनिम् मनोरथो महानेश हृदि सम्परिवर्तते यदहन्तम् मुनिवरम् शुश्रूषेयमपि स्वयम् इति रामस्य समुनिः श्रुत्वा धर्मात्मनो वचः सुतीक्ष्णः प्रत्युवाचेदम् प्रीतो दशरथात्मजम् अहमप्येतदेव त्वाम् वक्तुकामः स लक्ष्मणम् अगस्त्यमभिगच्छेति सीतया सह राघव दिष्ट्या त्विदानीमर्थेऽस्मिन् स्वयमेव ब्रवीषि माम् अयमाख्यामि ते राम यत्रागस्त्यो महामुनिः योजनान्याश्रमात्तात याहि 4 वै ततः दक्षिणेन महान् श्रीमानगस्त्यभ्रातुराश्रमः स्थलीप्रायवनोद्देशे पिप्पलीवनशोभिते बहुपुष्पफले रम्ये नानाविहगनादिते पद्मिन्यो विविधास्तत्र प्रसन्नसलिलाशयाः हंसकारण्डवाकीर्णाश्चक्रवाकोपशोभिताः तत्रैकाम् रजनीम् युष्य प्रभाते रामगम्यताम् दक्षिणाम् दिशमास्थाय वनखण्डस्य पार्श्वतः तत्रागस्त्याश्रमपदम् गत्वा योजनमन्तरम् रमणीये वनोद्देशे बहुपादपशोभिते रंस्यते तत्र वैदेही लक्ष्मणश्च त्वया सह स हि रम्यो वनोद्देशो बहुपादपसंयुतः यदि बुद्ध्यः कृता द्रष्टुमगस्त्यन्तम् महामुनिम् अद्यैव गमने बुद्धिम् रोचयस्व महामते इति रामो मुनेः श्रुत्वा सह भ्रात्राभिवाद्य च प्रतस्थेऽगस्त्यमुद्दिश्य सानुगः सह सीतया पश्यन् वनानि चित्राणि पर्वतांश्चाभ्रसन्निभान् सरांसि सरितश्चैव पथि मार्गवशानुगान् सुतीक्ष्णेनोपदिष्टेन गत्वा तेन पथा सुखम् इदम् परमसम्भृष्टो वाक्यम् लक्ष्मणमब्रवीत् एतदेवाश्रमपदम् नूनम् तस्य महात्मनः अगस्त्यस्य मुनेर्भ्रातुर्दृश्यते पुण्यकर्मणः यथा हीमे वनस्यास्य ज्ञाताः पथि सहस्रशः सन्नताः फलभारेण पुष्पभारेण च द्रुमाः पिप्पलीनाम् च पक्वानाम् वनादस्मादुपागतः गन्धोऽयम् पवनोत्क्षिप्तः सहसा कटुकोदयः तत्र तत्र च दृश्यन्ते संक्षिप्ताः काष्ठसञ्चयाः लूनाश्च परिदृश्यन्ते दर्भा वैदूर्यवर्चसः एतच्च वनमध्यस्थम् कृष्णाभ्रशिखरोपमम् पावकस्याश्रमस्थस्य धूमाग्रम् सम्प्रदृश्यते विविक्तेषु च तीर्थेषु कुतः स्नानाद्विजातयः पुष्पोपहारम् कुर्वन्ति कुसुमैः स्वयमर्जितैः ततः सुतीक्ष्णवचनम् यथा सौम्यमया श्रुतम् अगस्त्यस्याश्रमो भ्रातुर्नूनमेष भविष्यति निगृह्यतरसा मृत्युम् लोकानाम् हितकाम्यया यस्य भ्रात्रा कृतेयम् दिक्शरण्या पुण्यकर्मणा इहैकदा किल क्रूरो वातापिरपि चेल्वलः भ्रातरौ सहितावास्ताम् ब्राह्मणघ्नौ महासुरौ धारयन् ब्राह्मणम् रूपमिल्वलः संस्कृतम् वदन् आमन्त्रयति विप्रान् स श्राद्धमुद्दिश्य निर्घृणः भ्रातरम् संस्कृतम् कृत्वा ततस्तम् मेषरूपिणम् तान् द्विजान् भोजयामास श्राद्धदृष्टेन कर्मणा ततो भुक्तवताम् तेषाम् विप्राणामिल्वलोऽब्रवीत् वातापे निष्क्रमस्वेति स्वरेण महता वदन् ततो भ्रातुर्वचः श्रुत्वा वातापिर्मेषवन्नदन् भित्त्वा शरीराणि ब्राह्मणानाम् विनिष्पतत् ब्राह्मणानाम् सहस्राणि तैरेवम् कामरूपिभिः विनाशितानि संहत्य नित्यशः पिशिता शनैः
अगस्त्येन तदा देवैः प्रार्थितेन महर्षिणा अनुभूय किल श्राद्धे भक्षितः स महासुरः ततः सम्पन्नमित्युक्त्वा दत्त्वा हस्ते वने जनम् भ्रातरम् निष्क्रमस्वेति चेल्वलः समभाषत स तदा भाषमाणम् तु भ्रातरम् विप्रघातिनम् अब्रवीत् प्रहसन् धीमानगस्त्यो मुनिसत्तमः कुतो निष्क्रमितुम् शक्तिर्मया जीर्णस्य रक्षसः भ्रातुस्तुमेष रूपस्य गतस्य यमसादनम् अथ तस्य वचः श्रुत्वा भ्रातुर्निधनसंश्रितम् प्रदर्शयितुमारेभे मुनिम् क्रोधान्निशाचरः सोऽभ्यद्रवद्विजेन्द्रम् तम् मुनिना दीप्ततेजसा चक्षुषानलकल्पेन निर्दग्धो निधनम् गतः तस्यायमाश्रमो भ्रातुस्तटाकवनशोभितः विप्रानुकम्पयायेन कर्मेदम् दुष्करम् कृतम् एवम् कथयमानस्य तस्य सौमित्रिणा सह रामस्यास्तम् गतः सूर्यः सन्ध्याकालोऽभ्यवर्तत उपास्य पश्चिमाम् सन्ध्याम् सह भ्रात्रा यथाविधि प्रविवेशाश्रमपदम् तमृषिम् चाभ्यवादयत् सम्यक् प्रतिगृहीतस्तु मुनिना तेन राघवः न्यवसत्ताम् निशामेकाम् प्राश्यमूलफलानि च तस्याम् रात्र्याम् व्यतीतायामुदिते रविमण्डले भ्रातरम् तमगस्त्यस्य आमन्त्रयत राघवः अभिवादये त्वाम् भगवन् सुखमस्नुषितो निशाम् आमन्त्रये त्वाम् गच्छामि गुरुम् ते द्रष्टुमग्रजम् गम्यतामिति तेनोक्तो जगाम रघुनन्दनः यथोद्दिष्टेन मार्गेण वनम् तच्चावलोकयन् नीवारान् पनसान् सालान् मञ्जुलांस्ति निशांस्तथा चिरिबिल्वान् मधुकांश्च बिल्वानथ च तिन्दुकान् पुष्पितान् पुष्पिताग्राभिर्लताभिरुपशोभितान् तदर्श रामः शतशस्तत्र कान्तारपादपान् हस्तिहस्तैर्विमृदितान् वानरैरुपशोभितान् मत्तैः शकुनिसङ्घैश्च शतशः प्रतिनादितान् ततो ब्रवीत् समीपस्थम् रामो राजीवलोचनः पृष्ठतोऽनुगतम् वीरम् लक्ष्मणम् लक्ष्मिवर्धनम् स्निग्धपत्रा यथा वृक्षा यथा क्षान्ता मृगद्विजा आश्रमो नातिदूरस्थो महर्षेर्भावितात्मनः अगस्त्य इति विख्यातो लोके स्वेनैव कर्मणा आश्रमो दृश्यते तस्य परिश्रान्तश्रमापहः प्राज्यधूमाकुलवनश्चीरमाला परिष्कृतः प्रशान्तमृगयूथश्च नानाशकुनिनादितः निगृह्यतरसा मृत्युम् लोकानाम् हितकाम्यया दक्षिणादिकृता येन शरण्या पुण्यकर्मणा तस्येदमाश्रमपदम् प्रभावाद्यस्य राक्षसैः दिगियम् दक्षिणात्रासाद्दृश्यते नोपभुज्यते यदा प्रभृति चाक्रान्त दिगियम् पुण्यकर्मणा तदा प्रभृति निर्वैराः प्रशान्ता रजनीचराः नाम्ना चेयम् भगवतो दक्षिणादिक्प्रदक्षिणा प्रथिता त्रिषु लोकेषु दुर्धर्षा क्रूरकर्मभिः मार्गम् निरोद्धुम् सततम् भास्करस्याचलोत्तमः सन्देशम् पालयंस्तस्य विन्ध्यशैलो न वर्धते अयम् दीर्घायुषस्तस्य लोके विश्रुतकर्मणः अगस्त्यस्याश्रमः श्रीमान् विनीतमृगसेवितः एष लोकार्चितः साधुर्हिते नित्यम् रतः सताम् अस्मानधिगतानेष श्रेयसा योजयिष्यति आराधयिष्याम्यत्राहमगस्त्यम् तम् महामुनिम् शेषम् च वनवासस्य सौम्यवत्स्याम्यहम् प्रभो अत्र देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अगस्त्यम् नियताहाराः सततम् पर्युपासते नात्र जीवेन्मृषावादी क्रूरो वा यदि वा शठः नृशंसः पापवृत्तो वा मुनिरेष तथाविधः
अत्र देवाश्च यक्षाश्च नागाश्च पतगैः सह वसन्ति नियताहारा धर्ममाराधयिष्णवः अत्र सिद्धा महात्मानो विमानैः सूर्यसन्निभैः त्यक्त्वा देहान्नवैर्देहैः स्वर्याताः परमर्षयः यक्षत्वममरत्वम् च राज्यानि विविधानि च अत्र देवाः प्रयच्छन्ति भूतैराराधिताः शुभैः आगतास्माश्रमपदम् सौमित्रे प्रविशाग्रतः निवेदयेह माम् प्राप्तमृषये सह सीतया इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 11 सर्गः।